ॐ नमो भगवते वासुदेवाय। अथ षट्षष्टितमोऽध्यायः। श्रीशुक उवाच नन्दव्रजं गते रामे करुषाधिपतिर्नृप वासुदेवोऽहमित्यज्ञो दूतं कृष्णाय प्राहिणोत्। त्वं वासुदेवो भगवानवतीर्णो जगत्पतिः इति प्रस्तोभितो बालैर्मेन आत्मानमच्युतं दूतं च प्राहिणोन्मन्दः कृष्णायाव्यक्तवर्त्मने। द्वारकायां यथा बालो नृपो बालकृतो बुधः दूतस्तु द्वारकामेत्य सभायामास्थितं प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत्। वासुदेवोऽवतीर्णोऽहमेक एव न चापरः भूतानामनुकम्पार्थं त्वं तु मिथ्याभिधां त्यज। यानि त्वमस्मच्चिह्नानि मौढ्याद्बिभर्षि त्यक्त्वैहि मां त्वं शरणं नो चेद्देहि ममाहवम्। श्रीशुक उवाच कथनं तदुपाकर्ण्य पौण्ड्रकस्याल्पमेधसः उग्रसेनादयः सभ्या उच्चकैर्जहसुस्तदा। उवाच दूतं भगवान् परिहासकथामनु उत्स्रक्षे मूढचिह्नानि यैस्त्वमेवं विकथसे। मुखं तदपि धायाज्ञ कङ्कगृध्रवटैर्वृतः सैष्यसे हतस्तत्र भविता शरणं सुनाम्। इति दूतस्तदाक्षेपं स्वामिने सर्वमाहरत्। कृष्णोऽपि रथमास्थाय काशीमुपजगामः पौण्ड्रकोऽपि तदुद्योगमुपलभ्य महारथः। अक्षौहिणीभ्यां संयुक्तो निश्चक्रामपुराद्रुतं तस्य काशीपतिर्मित्रं पार्ष्णिग्राहोऽन्वयान्नृप। अक्षौहिणीभिस्तिसृभिरपश्यत् पौण्ड्रकं हरिः। शङ्खार्यसि गदासार्ङ्ग श्रीवत्साद्युपलक्षितं बिभ्राणं कौस्तुभमणिं वनमालाविभूषितं कौसेयवाससीपीते वसानं गरुडध्वजम् अमूल्यमौल्याभरणं स्फुरन्मकरकुण्डलं दृष्ट्वा तमात्मनस्तुल्य वेषं कृत्रिममास्थितं यथा नटं रङ्गगतं विजहासभृशं हरिः। शूलैर्गदाभिः परिघैः शक्तृष्टिप्रासतोमरैः असिभिः पट्टिशैर्बाणैः प्राहरन्नरयो हरिम्। कृष्णस्तु तत्पौण्ड्रककाशिराजयोर्बलं गजस्यन्दनवाजिपत्तिमत् गदासि चक्रे शुभिरार्दयद्भृशं यथा युगान्ते हुतभुक्पृथक् प्रजाः। आयोधनं तद्रथवाजिकुञ्जर द्विपत्खरोष्ट्रैररिणाभखण्डितैः बभौचितं मोदवहं मनस्विना मा क्रीडनं भूतपतेरिवोल्बणम्। अथाह पौण्ड्रकं सौरिर्भो भोः पौण्ड्रक यद्भवान् दूतवाक्येन मामाह तान्यस्त्राण्युत्सृजामि ते। त्याजयिष्येऽभिधानं मे यत्त्वयाज्ञमृषा धृतं व्रजामि शरणं तेऽद्य
यदि नेच्छामि संयुगम् इति क्षिप्त्वा सितैर्बाणैर्विरथीकृत्य पौण्ड्रकं शिरोवृश्चदरथाङ्गेन वज्रेणेन्द्रो यथा गिरेः तथा काशीपतेः कायाच् छिर उत्कृत्य पत्रिभिः न्यपातयत काशीपुर्यां पद्मकोशमिवानिलः। एवं मत्सरिणं हत्वा पौण्ड्रकं ससखं हरिः द्वारकामाविशतसिद्धैर्गीयमानकथामृतः स नित्यं भगवद्ध्यान प्रध्वस्ताखिलबन्धनः बिभ्राणश्च हरेराजन् स्वरूपं तन्मयोऽभवत्। शिरः पतितमालोक्य राजद्वारे सकुण्डलं किमिदं कस्य वा वक्त्रमिति संशिशिरे जनाः। राज्ञः काशीपतेर्ज्ञात्वा महिष्यः पुत्रबान्धवाः पौराश्च हाहता राजन् नाथ नाथेति प्रारुदन्। सुदक्षिणस्तस्य सुतः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्याम्यपचितिं पितुः इत्यात्मनाभिसन्धाय सोपाध्यायो महेश्वरं सुदक्षिणोऽर्चयामास परमेण समाधिना। प्रीतो विमुक्ते भगवान् तस्मै वरमदाद्भवः पितृहन्त्रिवधोपायं सबव्रे वरमीप्सितं। दक्षिणाग्निं परिचर ब्राह्मणैः सममृत्विजम् अभिचारविधानेन स चाग्निः प्रमथैर्वृतः साधयिष्यति संकल्पमब्रह्मण्ये प्रयोजितः इत्यादिष्टस्तथा चक्रे कृष्णायाभिचरन् व्रती। ततोऽग्निरुत्थितः कुण्डान् मूर्तिमानतिभीषणः तप्तताम्रशिखाश्मश्रु रङ्गारोद्गारिलोचनः दंष्ट्रोग्रभ्रुकुटीदण्ड कठोरास्यः स्वजिह्वया आलिहन् श्रीकिणीनगनो विधुन्वन् स्त्रिशिखं ज्वलन् पद्भ्यां तालप्रमाणाभ्यां कम्पयन्नवनीतलं सोऽभ्यधावद्वृतो भूतैर्द्वारकां प्रदहन् दिशः तमाभिचारदहन मायान्तं द्वारकौकसः विलोक्य तत्र सुः सर्वे वनदाहे मृगा यथा अक्षैः सभायां क्रीडन्तं भगवन्तं भयातुराः। त्राहि त्राहि त्रिलोकेश बह्नेः प्रदहतः पुरं श्रुत्वा तज्जनवैक्लव्यं दृष्ट्वा स्वानां च साध्वसं शरण्यः सम्प्रहस्याः मा भैष्टेत्यवितास्म्यहं सर्वस्यान्तर्बहिः साक्षी कृत्यां माहेश्वरीं विभुः विज्ञाय तद्विघातार्थं पार्श्वस्थं चक्रमादिशत् तत्सूर्यकोटिप्रतिमं सुदर्शनं जाज्वल्यमानं प्रलयानलप्रभं स्वतेजसाखं ककुभोऽथरोदसी चक्रं मुकुन्दास्त्रमथाग्निमार्दयत् कृत्यानलः प्रतिहतः सरथाङ्गपाणे रस्त्रौजसा स नृपभग्नमुखो निवृत्तः वाराणसीं परिसमेत्य सुदक्षिणं तं सर्त्विग्जनं समदहत् स्वकृतोऽभिचारः
चक्रं च विष्णोस्तदनुप्रविष्टं वाराणसीं साट्टसभालयापणां सगोपुराट्टालककोष्ठसङ्कुलां सकोशहस्त्यस्वरथान्नशालाम् दग्ध्वा वाराणसीं सर्वां विष्णोश्चक्रं सुदर्शनं भूयः पार्श्वमुपातिष्ठत् कृष्णस्याक्लिष्टकर्मणः य एतच्छ्रावयेन्मर्त्य उत्तमश्लोकविक्रमं समाहितो वा शृणुयात् सर्वपापैः प्रमुच्यते। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पौण्ड्रकादिवधो नाम षट्षष्टितमोऽध्यायः।